ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರಗಳು ನನ್ನ ಹೆಸರು ಕಾವ್ಯ ನಾನಿವತ್ತು ಭಕ್ತಿಗೀತೆಯನ್ನು ಹಾಡುತ್ತಿದ್ದೇನೆ ಆ ಗಣನಾಯಕಾಯ ಗಣ ದೈವತಾಯ ಗಣಾಧ್ಯಕ್ಷಾಯ ಧೀಮಹಿ ಗುಣಶರೀರಾಯ ಗುಣಮಂಡಿತಾಯ ಗುಣೇಶಾನಾಯ ಧೀಮಹಿ गुणातीताय गुणाधीशा गुण प्रवेशा धीमह एकताय वक्रतुंडा गौरी तनियाम गजेशनाय बाचंद्रा श्री गणेशाय धीमहि एकताय वक्र तोंडा गौरी गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि गानचतुराय गानप्राणाय गानान्तरात्मने गानोत्सुकाय गानमत्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलस्थायिने गुरुविग्रमाय गुह्यप्रवराय சாராய தீத்தோமல்பாயம்தயஜய பிரதாயீமீசாயீமையண்டாயமையா दन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि ग्रन्थगीताय ग्रन्थगेयाय ग्रन्थातरात्मने गीतलीनाय गीताश्रयाय गीतवाद्यपटवे देयचरिताय गाय गौराय ഗൃപേ ഗായകാദീന വിഗ്രഹായ ഗംഗാജല പ്രണയവൃത്തെ ഗൗരീകനന്ദനീഹൃദയനന്ദന ഗൗരഭാനോത്സുക്കയ ഗൗരി പ്രണയാൗരിവണ ഗൗരഭാവായ ധീമോസഹസ്രാ ഗോവർദ്ധനയോപോമേ ഗുണാതീത ഗുണാധീശ ഗുണപ്രവിഷ്ടാ ധീമേകുണ്ടാ ഗൗരീതനയാീമേ